श्रीगुरुभ्यो नमः हरि ओम् वेनस्तत्पश्यत यद्यत्र विश्वं भवत्येकारूपम् इदं पृश्निरदुहज्जाय स्वरविदो अभियानुषतव्राः प्र तदवो चेदमृतस्य विद्वान् गन्धर्वो धाम परमं गुहायत त्रीणि पदानि निहिता गुहास्यायस्

यो देवानां नामधयेक सं प्रश्नं भुवनायन्ति सरवा परि द्यावा पृथि॒वी सद्यायमुपा तिष्ठे वाचमिव वक्तरिभुवनेष्ठ धास्युरेष नन्वेषो अग्निः परिविश्वा भुवनान्याय तन्तुं दृशेकम् यत्र दे॒वा अमृतमानसानाः समाने यो दिव्यो भुवानसियायस्पतिरेका भुवानशिया यस्पतिरेका एवमसि यो विक्ष्वीड्याः तन्त्वायौमि ब्रह्मणा दिव्यदेवानमस्ते अस्तु दिविते ते दिवि स्पृष्टयाजत सूर्यात्वगवयाता हरासो मृणाद्गन्धर्वो भुवानशिया यस्पतिरेका एवमसिसेवा अनवद्याभिस्समु जगम आभिरप्सरास्वपि गन्धर्वसित समुद्रासां सदानम् आहुर्यतः सद्य आ च पराचयन्ति अभ्रिये दिद्युन्नक् क्षत्रिये या विश्वासुं गन्धर्वं सचद्वे ताभ्यो वो दे॒वीर्नम इत्कृणोमि या क्लन्दास्तमीषी च योक्षगा मा मनो योग गंधरवा पत्नी व्योप्सराभ्यो करं <coughs> अदो यदा वधा वत्या वात कामधि परवातात